अथ श्रीसप्तर्षिरामायणम्। काश्यपोत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः, जमदग्निर्वसिष्ठश्च सप्तैते मुनिपुङ्गवाः। काश्यपः जातः श्रीरघुनायको दशरथान्मुन्याज्ञया ताटकाम्, हत्वा रक्षितकौशिकक्रतुवरः कृत्वा ह्यहल्याम् शुभाम्। भङ्क्त्वा रुद्रशरासनम् जनकजामुद्वाह्य रामस्ततः, जित्वा चाध्वनि भार्गवम् पुनरगात् सीता समेतः पुरम्। अत्रिः दास्यामन्थरया दया रहितया दुर्बोधया कैकयी, श्रीराम प्रथमाभिषेकसमये माताप्ययाचद्वरौ। भर्तारम् भरतः प्रशास्तु धरणीम् रामो वनम् गच्छता, इत्याकर्ण्यवचः स्वयम् दशरथो मौनीव तूष्णीम् स्थितः। भरद्वाजः श्रीरामः पितृशासनाद्वनमगात् सौमित्रिसीतान्वितः, गङ्गाम् प्राप्य जटाम् निबध्य सगुहः श्रीचित्रकूटे वसन्। कृत्वा तत्र पितृक्रियाम् स भरतो दत्त्वा भयम् दण्डके, गत्वागस्त्यमुनीश्वरम् तदुदितम् लब्ध्वा धनुश्चाक्षयम्। विश्वामित्रः गत्वा पञ्चवटीमगस्त्यवचनाद् दत्त्वा भयम् मौनिनाम्, पीत्वा शूर्पणखासकर्णयुगलघ्राणम् खरम् खण्डयन्। त्रातुम् सर्वमुनीश्वरान् विदलयन् मायामृगम् वालिनम्, तारारत्नमवैरिराज्यमखिलम् कर्तुम् च सुग्रीवसात्। गौतमः दूतो दाशरथिः सलीलमुदतिम् तीर्त्वा हनूमान् महान्, दृष्ट्वा शोकवने स्थिताम् जनकजाम् दत्त्वा भयम् मुद्रिकाम्। अक्षादीनसुरान् निहत्य महतीम् दग्ध्वा च लङ्काम् पुनः, श्रीरामान्तिकमेत्य देवजननी दृष्टा च सीता मया। जमदग्निः रामो बद्धपयोनिधिः कपिवरैर्वीरैर्नलाद्यैर्वृतः, लङ्काम् प्राप्य स कुम्भकर्णदनुजम् हत्वा रणे रावणम्। तस्याम् स्थाप्य विभीषणम् पुनरगात् सीतापतिः पुष्पकम्, यारूढः पुनरागतः स भरतः सिंहासनस्थो बभौ। वसिष्ठः हेमस्तम्भसहस्रषोडश महासौधान्तराग्रे लसत, वेदिस्थम् नवरत्नकीलितमहासिंहासने सीतया। शत्रुघ्नेन च लक्ष्मणेन भरतेनाराधितम् राघवम्, विश्वामित्रवसिष्ठपूर्वमुनिभिः पट्टाभिषिक्तम् भजे। श्रीरामो हयमेधमुख्यमखकृत् सम्यक् प्रजाम् पालयन्, कृत्वा राज्यमथानुजैश्च सुचिरम् भूरि स्वधर्मान्वितौ। पुत्रौ भ्रातृसुतान्वितौ कुशलवौ संस्थाप्य भूमण्डले, सोऽयोध्यापुरवासिभिश्च सरयुम् स्नात्वा प्रयातो दिवम्। श्रीरामस्य कथा सुधातिमधुरान् श्लोकानिमानुत्तमान्, ये शृण्वन्ति पठन्ति च प्रतिदिनम् पापौघविध्वंसिनः। श्रीमन्तो बहुपुत्रपौत्रसहिता भोगान् स्थिरम् भुञ्जते, भोगान्ते सह बान्धवाश्च सुचिरम् विष्णोर्लभन्ते पदम्।
भोगान्ते सह बान्धवाश्च सुचिरं विष्णोर्लभन्ते पदम्